व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानः श्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यमिति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते। एतस्मिन् महाभाष्य व्याख्याने अर्थवदधातुर्प्रत्ययः प्रातिपदिकम् इति सूत्रस्य व्याख्यानं साम्प्रतं प्रचलति। पूर्वदिने तत्र विचारः सञ्जातः यत् अर्थवत् समुदायानां समासः इत्युक्ते तत्र प्रकृति प्रत्यय समुदाय से प्रातिपदिक संज्ञा विषये दोषः स्यात्। तत्र बहुपटवः इत्यत्र कश्चन दोषः दत्तः, तद्विषये विचारः सञ्जातः। तत्रैव अग्रे भाष्यकारः कथयति यत् तस्यां पुनर्लुप्तं यान्या भक्तिः तस्याः प्रकृत्यनेकत्वात् अन्तोदात्तत्वं न भविष्यति। अर्थात् बहुपटवः इत्यत्र यदा प्रातिपदिक संज्ञा क्रियते सुबुलुकी तत्र टा घटक पुनः विभक्त्युत्पत्तौ सत्यां बहुपटवः इत्यत्र ट घटकः अकारः उदात्तः भवति चितः इति सूत्रेण। चेत् अन्तर्वर्तिनी विभक्तेः एव श्रवणं भवति इत्युच्यते, तदा बहुपटव इत्यत्र वकार घटकः अकारः उदात्तः स्यात् चितः इति सूत्रेण विचारः ह्यः कृतः आसीत्। अधुना भाष्यकारः कथयति एवं तर्हि आचार्य प्रवृत्ति ज्ञापयति भवति प्रकृति प्रत्यय समुदाय से प्रातिपदिक संज्ञा। अनेन विवेचनेन यत् सिद्ध्यति तदनुसारेण भाष्यकारः प्रतिपादयति आचार्य प्रवृत्ति ज्ञापयति। आचार्य नाम भगवान पाणिनिः, यतो भगवान पाणिनिः तस्य प्रातिपदिक संज्ञां विदधाति। अतः आचार्य प्रवृत्ति ज्ञापयति भवति प्रकृति प्रत्यय समुदाय से प्रातिपदिक संज्ञा। प्रकृति प्रत्यय समुदाय से प्रातिपदिक संज्ञा भवति। कया रीत्या ज्ञापयति इति प्रश्नः भवति। तदा उच्यते यद् अयम् अप्रत्ययः इति प्रतिषेधं शास्ति। यदा प्रत्ययान्तस्य प्रातिपदिक संज्ञा न स्यात् तस्याः प्राप्तिर् न भवेत् तर्हि निषेधोऽपि न स्यात्। प्राप्तौ सत्यां निषेधः, यदा प्राप्तिः तदा निषेधः। यदा प्रत्ययान्तानां प्रातिपदिक संज्ञायाः विधानं भवति या प्राप्नोति तदा तस्य निषेधाय अप्रत्ययः इति निषेधः प्रवर्तते। तेन ज्ञायते प्रकृति प्रत्यय समुदाय से प्रातिपदिक संज्ञा भवति इति आचार्य प्रवृत्ति ज्ञापयति। अर्थात् अधातु तत्र अर्थवदधातुर प्रत्ययः प्रातिपदिक सूत्रे अप्रत्ययः यः प्रतिषेधः तेन ज्ञाप्यते यत् प्रकृति प्रत्यय समुदाय से प्रातिपदिक संज्ञा भवति। यतो हि प्राप्नोति स च तदन्त प्रतिषेध। तदंत प्रत्ययांतस्य प्रातिपदिक संज्ञा प्रतिषेधः भवति। अत्र पुनः कश्चन विचारः भवति।
स तर्हि ज्ञापकार्थः प्रकृति प्रत्यय प्रतिषेधो वक्तव्यः। स तर्हि ज्ञापकार्थः प्रत्यय प्रतिषेधो वक्तव्यः, अर्थात केवलं प्रत्ययस्य प्रतिषेधः वक्तव्यः, प्रकृति प्रत्यय समुदायस्य प्रतिषेधः न वक्तव्यः। स च तर्हि ज्ञापकार्थः प्रत्यय प्रतिषेधो वक्तव्यः। ननु चायं प्राप्त्यर्थोऽपि वक्तव्यः। किं तात्पर्यम्? प्राप्त्यर्थो वक्तव्यः नाम प्रतिषेध प्राप्त्यर्थः वक्तव्यः। अत्र भाष्यकारः आक्षेप समये ज्ञापकार्थः प्रत्यय प्रतिषेधो वक्तव्यः इत्यत् कथनं वर्तते इति कथनमेव आदाय भगवता भट्टोजी दीक्षितेन अप्रत्यय इत्यत्र आवृत्तिं विधाय अप्रत्यय इत्यत्र प्रत्यय प्रतिषेधः प्रत्ययान्त प्रतिषेधः इति अर्थद्वयं कृतम्। प्रत्यय प्रतिषेधः इत्यनेन अनेन ज्ञायते यत् आचार्य पाणिनेः आचार्य पाणिनिना प्रत्यय प्रतिषेधोपि अभिमतः प्रत्ययान्त प्रतिषेधोपि अभिमतः तथा प्रतीयते। कथम एतस्य विषये विचारः भवति अग्रे करिष्यामः। स तर्हि ज्ञापकार्थः प्रत्यय प्रतिषेधो वक्तव्यः। ननु चायं प्राप्त्यर्थोऽपि वक्तव्यः। प्राप्त्यर्थो नाम अर्थात प्रत्यय प्रतिषेधोऽपि वक्तव्यः। अर्थो हि प्राप्तौ सत्यां प्रतिषेधः। यदा प्रत्ययस्य प्रातिपदिकसंज्ञा प्राप्तिः अनन्तरं तस्य प्रतिषेधः, अतः प्राप्त्यर्थोऽपि अपि शब्देन प्रत्ययोऽपि वक्तव्यः, तस्य प्रत्ययस्य प्रातिपदिकसंज्ञा निषेधोऽपि वक्तव्यः। अतएव भाष्यकारः अत्र कथयति सबदधाति तस्मिन् विषये नार्थः प्राप्त्यर्थेन, अर्थात् प्रत्यय प्रतिषेधेन प्रत्यान्त प्रतिषेधेन किमपि प्रयोजनं न सिद्ध्यति। कथं न सिद्ध्यति? यतो हि प्रत्यय प्रतिषेधः प्रत्यान्त प्रतिषेधः न स्यात् तर्हि प्रत्यान्तस्य प्रातिपदिकसंज्ञा स्यात्, तर्हि प्रयोजनं तु सिद्ध्यत्येव। कथमुच्यते नार्थः प्राप्त्यर्थेन, अर्थात् प्रत्यान्त प्रतिषेधेन प्रत्यय प्रतिषेधेन वा नार्थः न प्रयोजनमस्ति। कथमित्थं भवान् वदति? भाष्यकारः कथयति कृत्तद्धितग्रहणं नियमार्थं भविष्यति, कृत्तद्धितान्तस्यैव प्रत्यान्तस्य प्रातिपदिकसंज्ञा भविष्यति नान्यस्य प्रत्ययान्तस्य। अर्थात् कृत्तद्धि समासास् इति यत् सूत्रं कृदन्ततदादेः तदितान्तदादेः समासस्य प्रातिपदिकसंज्ञा भवति इत्ययं यः विचारः अत्र कृतः वर्तते सूत्रे, तेन ज्ञायते यत् कृदन्ततदादिभिन्नस्य तद्धितान्तदादिभिन्नस्य प्रत्ययान्तस्य प्रातिपदिकसंज्ञा न भवति इति स्वतः सिद्ध्यति। अन्यथा अत्र कृत्तद्धित समासास् इति सूत्रे तत्र प्रत्यय समासौ इत्येव ब्रूयात्। अत्र यः कृत्तद्धित ग्रहणं यत् पृथक्तया विशेषरूपेण कृतं वर्तते तेन ज्ञायते यत् कृत्तद्धित भिन्नाः ये प्रत्ययाः तदन्तः यः शब्दः तस्य प्रातिपदिकसंज्ञा न केनापि सूत्रेण भवति इत्यर्थः। तो अनयैव रीत्या कृत्तद्धित भिन्न प्रत्ययान्तानां स्वयमेव प्रातिपदिकसंज्ञा न स्यात्
तदर्थम अत्र अप्रत्ययग्रहणम अनर्थकमेव निष्प्रयोजनमेव इति वक्तुं शक्यते। अत्र पुनः विचारः भवति, स एषः अनन्यार्थः प्रत्ययप्रतिषेधो वक्तव्यः। अनन्यार्थः एतस्य किं तात्पर्यम्? अनन्यार्थः नाम ज्ञापनेन यः अर्थः सिद्ध्यति तस्मिन् विषये प्रत्ययप्रतिषेधः वक्तव्यः। यत्र ज्ञापनेन अर्थः न सिद्ध्यति तस्मिन् विषये प्रत्ययप्रतिषेधो न वक्तव्यः। अर्थात प्रकृति प्रत्यय समुदाय सवा प्रातिपदिक संज्ञा वक्तव्य। अत्र अयं तत्र विकल्पं प्रस्तौति भाष्यकारः। सः एषः अनन्यार्थः प्रत्ययप्रतिषेधो वक्तव्यः। अनन्यार्थः नाम प्रातिपदिक संज्ञां विहाय न किमपि अन्यत् प्रयोजनं वर्तते यस्य एवं भूतः प्रत्ययप्रतिषेधो वक्तव्यः अथवा प्रकृति प्रत्यय समुदाय सवा प्रातिपदिक संज्ञा वक्तव्या। किं करणीयम्? अत्र विकल्पद्वयम् आक्षेपेण प्रस्थापितं भगवता भाष्यकारेण। तत्र समाधानमपि वदति, उभयं न वक्तव्यम्। अनन्यार्थः प्रत्यय प्रतिषेधोऽपि न वक्तव्यः, प्रकृति प्रत्यय समुदाय प्रातिपदिक संज्ञापि न वक्तव्या। तर्हि किं वक्तव्यम्? किं वाचरणीयम्? उच्यते तुल्यजातीयस्य नियमः। यदर्थं तत्र ज्ञापनं भवति स एव अर्थः तुल्यजातीयः भवति। तुल्यजातीयस्यैव नियमः भवति, अतुल्यजातीयस्य नियमः न भवति। कस्य तुल्यजातीयः? यथा जातीयकानां। जातीय शब्दः अत्र प्रत्यय अर्थ है। यथा जी यथा प्रकारः, यथा स्वरूपम, येषां ते यथा जातीयकाः। यथा जातीयकानां समासः, यथा जातीयकानां समासः तथा जातीयकानामेव तत्र प्रतिषेधः। कथं जातीयकानां समासः? सुबन्तानां, सुबन्तानां समासः भवति। सः सुबा इति तु मुख्यं वर्तते समासस्य। सुबन्तं समर्थेन सुबन्तेन सह समस्यते, सुबन्तानां समासः। अत्र एतस्य सुबन्तानां समासः इत्यस्य व्याख्यानं नागे तत्र प्रदीपकारः अय्यटः करोति। एतच्च उपलक्षणम्, सुबन्तानाम् इति उपलक्षणं भवति। कस्य उपलक्षणं? भेद संसर्गद्वारक अर्थवत्वयुक्तानां, भेद संसर्ग द्वारक अर्थवतां सुबन्तानां, अर्थवत्वयुक्तानां अर्थवतां समासानां सुबन्तानां। तो यस्मात् सुबन्तानामपि समासो दृश्यते। यतो हि सुबन्तानाम् इत्यनेन केवलं सुबन्तानाम् इत्युच्यते, तदा उपपदमतिङ् इत्यनेन यत्र समासः भवति, यथा कुम्भं करोति इति कुम्भकारः, कुम्भ अस्कार, अत्र समासः भवति। कार इति सुबन्तः, सुबन्तं नास्ति सुबन्तम्। अत्र समासः एव न स्यात्। समासः चेत् स्यात् तर्हि एतस्य प्रातिपदिक संज्ञा न स्यात्। अतएव सुबन्तानाम् इति उपलक्षणं कस्य? भेद संसर्ग द्वारक अर्थवत्वयुक्तानां, भेद संसर्ग माध्यमेन अर्थवयुक्ताः
ये सुबन्ताः भवन्तु। ये समास घटकानि पदानि भवन्ति, तेषां तत्र बोधकं भवति, उपलक्षकं भवति। यथा अश्वक्रीति, अश्वं क्रीणाति, अश्वक्रीति इत्यत्र। अत्र गद्कारकोपदानं कृद्भिः समासनं प्राक् शुभोत्पत्तेः इति वचनात् शुभोत्पत्तेः प्राक् कृदन्तेन समासः भवति। तो अत्र यदा सुबन्तानाम् इत्यस्य भेद संसर्ग द्वारक अर्थवत्व युक्तानाम् इत्यर्थः क्रियते तदा दोषः न जायते इति कैयटः प्रतिपादितः। भेद संसर्ग द्वारक इत्यस्य किं तात्पर्यम् इत्येतस्मिन् विषये नागेशः वक्ति वाक्ये पदार्थयोर्विभागेनापि प्रयोगे सति इतर संसर्गाकांक्षा भेद संसर्गः। तो वाक्ये पदार्थयोः विभागेन अपि प्रयोगे अर्थात पृथक पृथक प्रयोगे सति यदा इतर संसर्गाकांक्षा अन्यस्य संसर्गस्य संबन्धस्य आकांक्षा भवति स एव भेद संसर्गः भेद संबन्धः। सह द्वारभूतः यस्य तादृश विशिष्टार्थवत्तस्य तद्युक्तानाम् एवं भूतानां पदानां समासः। यतो हि किमस्ति समासेऽपि वाक्येनैव तेन विशिष्टार्थवत्वं भवति। अत्र प्रकृति प्रत्ययोर्विभागः नास्ति। कथं परश्च इति कथनात्। एवं च समुदाय घटकाः भागाः स्वातन्त्र्येण प्रयोगार्हः अर्थवन्तः गृह्यन्ते इति नागेशः वदति। अतएव नागेशमतेन तत्र स्वातन्त्र्येण प्रयोगार्हत्वम् अर्थवत्वम् इति अर्थवत्वस्य लक्षणं तैः तत्र शब्देन्दुशेखरे तैः कृतं वर्तते। तेन रूपेण तत्र स्वीकृतं तैः। तत्र एवं तु जातम् यत् एवं भूतं सुबन्तानां समासः भवति फलतः ज्ञापकेन तथा भूतानामेव तत्र प्रतिषेधः स्यात्, अन्यस्य प्रतिषेधः न भवति। किन्तु न केवलं सुबन्तानाम् अथवा भेद संसर्गद्वारक अर्थवत् युक्तानामेव समासः भवति, अन्यत्रापि समासः दृश्यते। सुप्तिं समुदायस्य तत्र समासः भवति, तर्हि तस्यापि तत्र प्रातिपदिक संज्ञा वक्तव्या स्यात्। सुप्तिं समुदायस्यापि तर्हि प्रातिपदिक संज्ञा भवति, यतो हि सुप्तिं समुदायः धातुभिन्नः प्रत्ययभिन्नः प्रत्यान्तभिन्नः समुदायः भवति, तस्य समुदायस्य प्रातिपदिक संज्ञा स्यात्। तस्य निषेधोऽपि करणीयः। तदा भाष्यकारः वदति सुप्तिं समुदायस्य प्रातिपदिक संज्ञा आरभ्यते, तस्यापि तत्र निषेधः न भवति। कारणं किमस्ति? यतो हि तत्रापि समासः भवति। यतो हि तत्र मयूरव्यंसकादयश्च इति सूत्रे तत्र गणसूत्रं वर्तते। जहि कर्मणा बहुलमाभीक्ष्णे कर्तारं चाभिदधाति। अत्र जहि इत्येतत् कर्मणा
बहुलम समस्यते आभीक्षणे गम्ये समासेन चेत कर्ताभिधीयते इति एतस्य गणसूत्रस्य अर्थः। अर्थात जहि इति यत् क्रियापदम तस्य यत् कर्म तेन कर्मणा जहि इत्यस्य समासः भवति कदा आभीक्षणे गम्यमाने अपि च समासेन चेत कर्ताभिधीयते समास वाक्येनैव कर्तुः कथनं स्यात्। यथा अत्र जहि जोडः जहि स्तम्भः जोडं जहि स्तम्भं जहि इति विषये जहि कर्मणा बहुरमाभीक्षणं कर्तारं चाभिदधाति इति गणसूत्रेण मयूरवंशकादेश इति गणे पठितेन अत्र समासः भवति। समासत्वात् प्रातिपदिकसंज्ञा भवति। अत्र यः समासः तेन कश्चन नियमः भवति नियमार्थं भविष्यति। एतस्यैव सुप्तिङन्त समुदायस्य प्रातिपदिकसंज्ञा भवति नान्यस्य एतस्य नियमस्यापि ज्ञापकं भवति एतद् गणसूत्रं तेन प्रातिपदिकसंज्ञा एतस्य जायते। अपि च न केवलं सुप्तिङ समुदायस्य प्रातिपदिकसंज्ञायाः प्राप्तिर्भवति अथवा तत्र समासः भवति तिङ समुदायस्यापि प्रातिपदिकसंज्ञा भवति। तिङ समुदायस्यापि समासः तर्हि प्रातिपदिकसंज्ञा अपि समासत्वात् तिङ समुदायः तर्हि प्रातिपदिकसंज्ञा प्राप्नोति। भाष्यकारः कथयति तत्रापि न काचन हानिः यतो हि तिङ समुदायस्यापि प्रातिपदिकसंज्ञा आरभ्यते कथं तत्र तादृशः समासः भवति अतः प्रातिपदिकसंज्ञा भवति। समासः केन भवति नैर्वंशकादेश इति सूत्रे पठितं यत् आख्यातम् आख्यातेन क्रिया सातत्ये इति यत् गणसूत्रं वर्तते तेन तत्र समासः भवति। तत्र आस्नीत पिबता पचत भृज पचति भृज्यति चेति पचत भृज्यता खादति मोदते चेति खादत मोदता एवं रूपेण तत्र आख्यातम आख्याते क्रिया सातत्ये तत्र तिगंतम तिगंतेन समस्यते। अत्र आख्यात शब्द से तिगंत अर्थः। यद्यपि आख्यात पदेन नैयायिकाः मीमांसकाः तत्र तिङां ज्ञानं कुर्वन्ति किन्तु तिङां ग्रहणेन अत्र तत्र एतस्य गणसूत्रस्य अर्थः प्रस्फुटितः न स्यात् इति कृत्वा अत्र आख्यात शब्देन तिगन्तस्य तिगन्तस्य तिगन्तेन तत्र आख्यातम् आख्यातेन समस्यते तिगन्तं तिगन्तेन समस्यते क्रिया सातत्ये गम्यमाने इति एतस्य सूत्रस्य अर्थः भवति। अनया रीत्या अत्र यदा समासः समासत्वात् प्रातिपदिकसंज्ञा स्यात् प्रातिपदिकसंज्ञा कथं स्यात् अत्र तिङ समुदाय यतो हि अत्र तु प्रत्ययान्तत्वं वर्तते एव कथम् अत्र प्रातिपदिकसंज्ञा भवितुमर्हति। प्रातिपदिकसंज्ञा चेत् स्यात् तर्हि भवतः यत् कथनं सुबन्तानां तर्हि कथम् अत्र सुबन्तत्वं तु नास्ति यतो हि भवतः कथनं वर्तते तुल्यजातीयस्य नियमः यथा जातीयकानां समासः कथं जातिकानां तु सुबन्तानां समासः अत्र तु तिगन्त समुदायः वर्तते तिगन्तानां समासः कथमत्र स्यात्। भाष्यकारः सम्यक्तया समाधाति तिङ समुदायस्य प्रातिपदिकसंज्ञा आरभ्यते क्रिया आख्यातम् आख्यातेन क्रिया सातत्ये तन्नियमार्थं भविष्यति। एतदपि नियमार्थं भवति। एतस्यैव तिङ समुदायस्य प्रातिपदिकसंज्ञा भवति नान्यस्य अर्थात् अन्येषां तिङ समुदायानां प्रातिपदिकसंज्ञा न भवितुमर्हति यतो हि यत् कारणम् इत्थमस्ति यत् तत्र समेषामपि शाब्दिकानां प्राचीनानाम् आधुनिकानां वा एकः एव सिद्धान्तः प्रयुक्तानाम् अन्वाख्यानं न प्रयुक्तानां तु वेदादिषु ग्रन्थेषु
यत्र एवं भूताः प्रयोगाः समागताः तान् प्रयोगान् सम्यक्तया विचार्य अन्यैः शाब्दिकैः पाणिनिपूर्वकैः पूर्वोत्पन्नैः अथवा पाणिनिना पाणिनिः अनन्तरं ये च आचार्याः व्याकरणशास्त्रं कृतवन्तः ते च सर्वे तेषां प्रयुक्तानां शब्दानाम् अन्वाख्यानं विदधति। अतएव आख्यातम् आख्यातेन क्रिया सातत्ये इति तत्र मयूरविंशकादि गणे एतत् सूत्रं पठितम्। तेन एतत् सूत्र विहितः यः समासः तादृशः यः समस्त शब्दः तिगंत समुदाय रूपः तस्यैव प्रातिपदिक संज्ञा नियमात् भवति अन्येषां तिगंत समुदायानां न भवति। अत्र यदुच्यते प्रत्यय प्रतिषेध विषय केवलं प्रत्ययस्य प्रतिषेधः अत्र प्रत्यय प्रतिषेधः करणीयः वा न वा करणीयः इत्यपि विचारः भवति। तत्र भट्टोजीदीक्षितप्रभृतयः आचार्याः ते कथयन्ति यत् प्रत्ययस्यापि प्रातिपदिक संज्ञायाः तत्र प्राप्तिर्भवति केवलं प्रत्ययस्य तस्य निषेधाय प्रत्यय भिन्नमिति प्रत्ययान्त भिन्नमिति करणीयम्। यद्यपि प्रत्यय भिन्नम इति न करणीयम् इति नागेश प्रभृतीनां सिद्धान्तः। ते कथयन्ति केवलस्य प्रत्ययस्य प्रकृतेर्वा प्रयोगो न भवति। अतएव नागेशभट्टः एतत् संज्ञा फलभूत विभक्ति इतर संविहारानपेक्षया लोकेर्थवत्वं लोके तत्र तो एवं अत्र एतत् संज्ञा फलभूत विभक्ति इतर संविहारानपेक्षया लोकेर्थवत्वं तत्र कृतं वर्तते। तो अत्र एतस्मिन् विषये नागेशः कथयति यत् भाष्यानुसारेण यत् केवलस्य प्रत्ययस्य प्रयोगः न भवति केवलस्य प्रकृतेः प्रयोगः न भवति। दर्शयति तथा भाष्यकारः अर्थवत्ता नोपपद्यते केवलेन अवचनात्। अर्थवत्ता नोपपद्यते वृक्षशब्दस्य किं कारणं केवलेन अवचनात् न केवलं वृक्षशब्देन अर्थो गम्यते केन तर्हि सप्रत्ययकेन। पूर्वं न केवला प्रकृति प्रयोक्तव्या एतस्य विचारः भवति। लोके पदस्य प्रयोगः भवति वाक्यस्य प्रयोगः भवति। मुख्यतया तो वाक्यस्य प्रयोगः तद्घटकतया पदानामपि प्रयोगः। अर्थवत्ता पदेन वाक्येन वा गम्यते न तो केवलेन प्रकृति विशेषेण प्रत्यय विशेषेण वा भवति। अर्थवत्ता नोपपद्यते केवलेन अवचनात्
अर्थवत्ता नोपपद्यते वृक्ष शब्दस्य, अर्थात वृक्ष शब्दस्य केवलस्य वृक्ष शब्दस्य प्रयोगेण अर्थवत्ता लोके न उपपद्यते, न गम्यते। कथम? तत्र केवलस्याः प्रकृतेः अप्रयोगात्। किं कारणं? केवलेन अवचनात्। केवलेन अवचनात्, केवलेन तस्य उच्चारणाभावात्। केवल उच्चारणमपि न भवति। उच्यते इति वचनम्, केवलेन अवचनात्, अप्रयोगात्, अनुच्चारणात्। न केवलेन वृक्ष शब्देन अर्थः गम्यते। केवलेन प्रकृति रूपेण वृक्ष शब्देन अर्थः न गम्यते। केन तर्हि? सप्रत्ययकेन, अर्थात प्रत्यय विशिष्टः यदा वृक्ष शब्दः भवति, वृक्षः एवं रूपः, वृक्षौ वा इति एवं रूपः, वृक्षः वा इति एवं रूपः, सभिव्यक्तिकः भवति, सप्रत्ययः भवति, प्रत्ययेन सहितः भवति, तदा तेन अर्थः गम्यते। एवमेव न वा प्रत्ययेन नित्यसम्बन्धात् केवलस्य अप्रयोगः, अर्थात नापि केवलः प्रत्ययः। बहुत्र भगवता भाष्यकारेण इत्थं प्रतिपाद्यते। तो न वा एष दोषः। किं कारणं? प्रत्ययेन नित्यसम्बन्धात्, अर्थात प्रकृतिः प्रत्ययं विना न कुत्रापि उच्चार्यते। नित्यसम्बन्धः वयो वर्तते। नित्यसम्बन्धौ एतौ अर्थौ प्रकृतिः प्रत्ययः, अर्थात शब्दे प्रकृतिः अपि भवति, प्रत्ययः भवति। प्रकृतेः विशिष्ट समुदायः एव प्रयोगार्हः भवति। स्वातन्त्र्येण प्रयोगार्हत्वं प्रकृति विशिष्ट शब्दस्यैव भवति। केवलस्य प्रकृतेः, केवलस्य प्रत्ययस्य च प्रयोगार्हत्वं नास्ति। तो प्रत्ययेन नित्य संबंधात् केवलस्य प्रयोगो न भविष्यति। प्रत्यय नित्य संबंधात् केवलस्य वृक्ष शब्दस्य, अर्थात प्रत्यय रहितस्य प्रकृति मात्रस्य प्रयोगः न भविष्यति। यदा न भविष्यति तदा दोषः नास्ति। तत्र प्रश्नः भवति, यतो हि वृक्ष शब्दः चेत् अर्थवान् नास्ति, तर्हि तस्य प्रातिपदिक संज्ञैव न स्यात्। यदा प्रातिपदिक संज्ञैव न स्यात् तर्हि स्वादि विभक्त्याः कथं स्युः? प्रश्नः एवं भूतः वर्तते। भवान् किं विचारयति? केवलस्य वृक्ष शब्दस्य प्रयोगः न भवति, अर्थवत्ता तत्र नास्ति। अर्थवत्ता सप्रत्ययके वृक्ष शब्दे वर्तते, प्रत्ययरहिते नास्ति, अतः तस्य प्रयोगः न भवति। अतएव अत्र भाष्यकारः वक्ति अन्यद् भावान् पृष्टः अन्यदाचष्टे। अस्माकं प्रश्नः भिन्नः, भवताम् उत्तरमपि भिन्नं। यादृशं प्रश्नः, यादृशः प्रश्नः तादृशम् उत्तरं नास्ति। यदा आम्रान् पृष्टः कोविदारान् आचष्टे, यदा कश्चन आम्रवृक्षः कुत्र अस्ति, तत्र उत्तरः कश्चन कोविदारः वृक्षः अत्र अस्ति। कोविदार वृक्ष विषये प्रश्नः एव नास्ति, तर्हि उत्तरं कथं तथादृशं जातम्? अत्र प्रश्नः भवति यत् केवलस्य प्रकृतेः अर्थवत्ता अस्ति न वा? चेद अर्थवत्ता नास्ति तर्हि प्रातिपदिक संज्ञैव न स्यात्। यतो अर्थवत् शब्दस्य प्रातिपदिक संज्ञा भवति। यदा वृक्ष शब्दः अर्थवान् नास्ति, यतो हि भवान् एतस्य अर्थः कः कृतः वर्तते? अर्थवत्वस्य। स्वातन्त्र्येण प्रयोगार्हत्वम् अर्थवत्वम्। वृक्ष शब्दस्य प्रकृति प्रत्ययरहितस्य केवलस्य स्वातन्त्र्येण प्रयोगार्हता एव नास्ति। यतो हि निर्विभक्तिकस्य प्रयोगः न भवति,
तथा अर्थवत्वाभावात् कथम एतस्य प्रातिपदिक संज्ञा जात स्यात् अयं प्रश्नः एतस्य उत्तरमपि तादृशं स्यात्। भवान् तथा कथयति यतो हि अत्र प्रश्नः का भवति अर्थवत्ता न उपपद्यते केवलेन अवचनात् केवलस्य प्रकृति विशेषस्य शब्दस्य प्रयोगस्य अदर्शनात् तत्र अर्थवत्ता न सिद्ध्यति। यदा अर्थवत्ता न सिद्ध्यति तर्हि प्रातिपदिक संज्ञैव न स्यात् प्रातिपदिक संज्ञाभावात् सुबुत्पत्तिर्न स्यात् तर्हि पदस्वरूपं कथं तिष्ठेत् इति प्रश्नः। तस्मिन् विषये किञ्चित् कथनीयं स्यात्। अत्र भवान् तस्य भिन्नमेव उत्तरं दत्तवान्। अतएव तत्र भाष्यकारः तस्य उपहासं विदधाति। आम्रान् पृष्टः कोविदानान् आचष्टे अर्थवत्ता नोपपद्यते केवलेन अवचनात् इति कथनस्य किम् इति भवान् अस्माभिः चोदितः केवलस्य अप्रयोगे हेतुमात्। अत्र केवलस्य प्रकृति विशेषस्य वृक्षशब्दस्य प्रयोगः न भवति इति भवान् कथितवान्। अस्माकं प्रश्नः तादृशः नास्ति। तदा उच्यते एवं च किल नाम कृत्वा चोद्यते अर्थात् एवमस्ति तर्हि अस्माभिः तस्य विषये उच्यते समुदायस्य अर्थे प्रयोगात् अवयवानाम् अप्रसिद्धिः। यदा समुदायस्य अर्थे प्रयोगः भवति तर्हि अवयवानां लोके प्रयोगस्य अप्रसिद्धिः। लोके प्रयोगः एव न स्यात्। यदा प्रयोगः न स्यात् तर्हि अर्थवत्ता न स्यात्। यतो हि यथा पूर्वं स्मरितम् अस्माभिः यत् स्वातन्त्र्येण प्रयोगार्थम् अर्थवत्वं तादृश अर्थवत्वम् अत्र नास्ति। कथं तत्र प्रातिपदिक संज्ञा स्यात् तस्य सम्यक्तया उत्तरं विदधाति भाष्यकारः। सिद्धं तु अन्वय व्यतिरेकाभ्याम् अन्वय व्यतिरेकाभ्यां सिद्धमेतत् कथम् अन्वय व्यतिरेकाच्च प्रश्नः भवति कः असौ अन्वयः कः व्यतिरेकः कीदृशः अत्र अन्वय व्यतिरेकः भवति। तत्र उच्यते इह वृक्ष इत्युच्यते कश्चित् शब्दः श्रूयते वृक्ष शब्दः अकारान्तः सकारश्च प्रत्ययः। वृक्षः इत्युक्ते कश्चित् शब्दः श्रूयते। किं श्रूयते तत्र वृक्ष इति स प्रत्यय इति। वृक्ष शब्दः अकारान्तः सकारश्च प्रत्ययः इति श्रूयते। अर्थोपि कश्चित् गम्यते। यदा अत्र वृक्ष शब्दस्य अर्थः कः मूलस्कन्ध फल पलाशवान् यः सः वृक्षः भवति। यत्र मूलं भवति स्कन्धः भवति फलानि भवन्ति पत्राणि भवन्ति एवं भूतः कश्चन वस्तु विशेषः वृक्षः इति वृक्ष शब्दार्थ। सुप्रत्ययस्य तत्र एकत्वम् अर्थः कर्तृत्वम् अर्थः। तो मुखरूपेण तत्र एकत्वम् अर्थः एतस्य इति सूचयति। एकत्वं च गम्यते। वृक्षौ इत्युक्ते कश्चित् शब्दः हीयते कश्चित् उपजायते कश्चित् अन्वयी। अत्र वृक्षौ इति उच्चारणे सति कश्चित् शब्दः हीयते। अत्र सकार शब्दः हीयते कश्चित् उपजायते औकारः उपजायते। अत्र औ इत्यस्य केन अन्वयः अत्र वृक्ष शब्दः अकारान्तोऽन्वयी अर्थात् अकारान्तः वर्तते। अर्थोऽपि कश्चित् हीयते कश्चित् उपजायते कश्चित् अन्वयी। यथा एकत्वं हीयते द्वित्वम् उपजायते। मूलस्कन्ध फलपलाशवानान्वयी एवं रूपेण अन्वयः भवति।
तेन मन्यामहे तेन अस्माभिः ज्ञायते यत् यः शब्दः हीयते तस्य असौ अर्थः यः हीयते तस्य यः शब्दः तत्र नास्ति यथा स शब्दः नास्ति तस्य अर्थः कः एकत्वम् अर्थः तो यः शब्दः हीयते तस्य असौ यः अर्थः सोऽपि हीयते एकत्वम् अर्थः यः शब्दः उपजायते कः शब्दः उपजायते औ इति शब्दः उपजायते तस्य असौ यः अर्थः कः अर्थः द्वित्वम् अर्थः स उपजायते तो यह शब्दः अन्वयी पूर्वं वृक्ष शब्दः अन्वयी पश्चात मूल स्कंद फल पलाशान पलाशान्वयी पलाशवान अन्वयी तो सह अर्थागम्यते तात्पर्यं किमस्ति यत् यः कश्चन शब्दः वर्तते तस्य एकः मूलार्थः अपरः तात्पर्यार्थः यश्च तत्र प्रत्ययः वर्तते तस्य एकत्वं द्वित्वं बहुत्वं वा अर्थः यस्य प्रयोगः भवति तेन प्रयोगेण तस्य अर्थः गम्यते अन्यः अर्थः न प्रतीयते पुनः यदा अन्यः तत्र प्रत्ययः आयाति तस्य अर्थः गम्यते यः प्रयुक्तः पूर्वभाषित तस्य प्रयोगः न भवति अतः यस्य शब्दस्य हानिः तथैव तत्र तस्य अर्थस्यापि हानिः भवति एवं रूपेण अस्य स्वरूपं जायते शब्दस्य अनेन ज्ञायते यत् यद्यपि प्रयोगार्हता केवलं प्रत्ययान्तस्य वर्तते तथापि आरोपित अर्थवत्ता प्रकृतौ अपि वर्तते प्रत्ययेपि वर्तते आरोपित अर्थवत्वमादायैव वृक्षादि शब्दानां प्रातिपदिक संज्ञा भवति तेन तेभ्यः सुवादि प्रत्ययानां विधानं जायते तादृशः विचारः भगवता भाष्यकारेण उच्यते विषमः उपन्यासः बहवो हि शब्दाः एकार्थाः भवन्ति तत्र किं स्यात् तात्पर्यं यथा वृक्षः वर्तते अनन्तरं पटः वर्तते अनन्तरं कश्चन अन्यो वा शब्दः वर्तते तत्र प्रयोगेण तस्य शब्दस्य तत्र प्रयोगः अनन्तरं कश्चित् अन्यस्य प्रत्ययस्य प्रयोगः कदाचित् अन्यस्य शब्दस्य प्रयोगः इति भिन्न भिन्न प्रयोगेण तस्य सह अर्थः ज्ञायते किन्तु यदा पर्यायवाचिनः शब्दाः प्रयुज्यन्ते तदा तो शब्दस्य भिन्नता भवति अर्थस्य तु भिन्नता न भवति तर्हि तदा ज्ञानं कथं स्यात् विषमः उपन्यासः बहुविध शब्दाः एकार्थाः भवन्ति एकार्थः नाम समानार्थः समानार्थकः एकस्यैव व्यक्तिविशेषस्य वाचकः यथा इंद्रः शक्रः पुरुहूतः पुरंदरः एवं कंदुः कोष्ठः कुसूलः अत्र इंद्रः शक्रः पुरुहूतः पुरंदरः एते सर्वे शब्दाः इन्द्रस्य वाचकः भवन्ति एवं कंदुः कोष्ठः कुसूलः इत्येपि शब्दाः एकस्यैव अर्थस्य वाचकः एकश्च शब्दः बहुवर्थोऽपि भवति यदा अक्षाः पादाः माषाः अत्राप अक्ष इति शब्देन गवाक्षोऽपि गृह्यते तत्र येषां यैः क्रीडनं भवति तेऽपि अक्षाः गृह्यन्ते एवं एकः एव शब्दः अनेकान् अर्थान् वक्ति एवं पादशब्दः तत्र पादस्यपि वाचकः भवति तत्र चतुर्थभागस्यापि वाचकः भवति अन्येषामपि अर्थानां वाचकः भवति एवमेव माषशब्दोऽपि तथैव वर्तते तो यदा एते सर्व शब्दाः ये शब्दाः बहुहार्थकाः सन्ति तर्हि एकस्मिन्नेव शब्दप्रयोगे बहवः अर्थाः उपस्थिताः स्युः
तदा किं स्यात् तत्र कीदृशम् अर्थवत्वं गृहीतव्यं वर्तते इति प्रश्नः भवति। एतस्मिन् विषये भाष्यकारः स्वयमेव जिज्ञासते भवतु न तर्हि अत्र का विचारणा स्यात् अतः किम् तत्रोच्यते न साधीया अर्थवत्ता सिद्धा भवति। अत्र साधीया अर्थवत्ता न सिद्धा भवति। साधीया नाम किम्? साधीया अर्थवत्ता का वर्तते? प्रकृति सर्वान् अर्थान् अभिददाति द्योतिकास्तु विभक्त्या इति सिद्धैव अर्थवत्ता साधीया कथ्यते। प्रकृति सर्वान् अर्थान् कथयति विभक्तया द्योतिकाः सन्ति इति सिद्धा या अर्थवत्ता सा साधीया अर्थवत्ता उच्यते। तो सा अत्र न भवितुमर्हति। भाष्यकारः तस्य विषये विचारयति कथयति न ब्रूमः अर्थवत्ता न सिद्ध्यति। एवं न कथयामः यत् अत्र अर्थवत्ता एव न सिद्ध्यति अपितु वर्णिता अर्थवत्ता अन्य व्यतिरेकाभ्यामेव। तत्र वर्णिता अर्थवत्ता अन्य व्यतिरेकाभ्यामेव सिद्ध्यति। तत्र कुत एतत् अयं प्रकृत्यर्थोऽयं तत्र कुतः एतत् अयं प्रकृत्यर्थः अयं प्रत्यार्थः। यदा अर्थवत्ता वर्णिता अर्थवत्ता अन्य व्यतिरेकाभ्याम सिद्ध्यति तदा अयं यतोहि तेन शब्देन प्रकृति प्रत्ययान्तेनैव अर्थवत्ता गम्यते तदा अयं प्रकृत्यर्थो वा वर्तते प्रत्यार्थो वा वर्तते एतस्य ज्ञानं कथं स्यात्? एवं न वक्तुं शक्यते यत् प्रकृतिरेव प्रकृति प्रत्यययोः अर्थौ कथयति अथवा प्रत्ययः एव प्रकृति प्रत्यययोः अर्थौ कथयति। यदा एवं नास्ति तदा ज्ञानं कथं स्यात् यत् प्रकृति मात्रेणापि अर्थवत्ता ज्ञाता भवितुमर्हति। उच्यते सामान्य शब्दा एते एवं स्युः। सामान्य शब्दाः ये सन्ति ते एवं भूताः भवन्ति। तत्र प्रकृतिः सामान्य शब्देषु प्रकृतिश्च सर्वान् अर्थान् कथयेत्। अत्र यथा वृक्षः इत्युक्ते सर्वा संख्या प्रतीयेत प्रत्ययो वा सर्वस्य प्रातिपदिक अर्थं कथयेत् सामान्य शब्द स्वीकार्य। तो सामान्य शब्दाश्च नान्तरेण विशेषं प्रकरणं विशेषेषु अवतिष्ठन्ते। सामान्य शब्दाः के सन्ति? सामान्य शब्दाः विशेष शब्दाः। विशेष शब्दाः ये सन्ति ये प्रकरणेन अन्यम् अर्थं भिन्ने भिन्ने प्रकरणे सति भिन्नम् अर्थम् अन्ये प्रकरणे तत्र अन्यम् अर्थं वा ते प्रतिपादयन्ति। किन्तु सामान्य शब्दाः ये सन्ति सत्सु प्रकरणेष्वपि स्वयं तमेव अर्थम् उपस्थापयन्ति। ते सामान्य शब्दाः। सामान्य शब्दाश्च नान्तरेण विशेषं प्रकरणं विशेषम अंतरेण प्रकरणं वा अंतरेण विशेष अवस्थायां प्रकरण विशेषावस्थायां वा विनैव ते स्वकीयं विशेष अर्थं तत्ते कथयन्ति विशेषेषु अवतिष्ठन्ति। यतस्तु खलु नियोगतः वृक्षयुक्ति ते स्वभावतः कश्चित् अर्थे प्रतीति उपजायते। अर्थात यदा सामान्येन वृक्षः इति
नियोगतः अर्थात सामान्य रूपेण प्रयोगेण वृक्षः इत्यस्य उच्चारणं क्रियते तदा स्वभावतः कस्मिंश्चित् अर्थे प्रतीतिः उपजायते। वृक्षेतेन कश्चन एवं भूतः यः अर्थः मूलस्कन्ध फलफलाश्वान रूपः तस्य अर्थस्य प्रतीतिः उपजायते। अयं स्वाभाविकी प्रतीतिः। अतएव वृक्ष शब्दः पट शब्दः एते सर्वे शब्दाः सामान्य शब्दाः कथ्यन्ते। अतो मन्यामहे यत्र प्रकरणेन अर्थ विशेषस्य संप्राप्तिर्भवति ते सामान्य शब्दाः भवन्ति। अतएव अतो मन्यामहे नेमे सामान्य शब्दाः एते सामान्य शब्दाः न भवन्ति। नेमे सामान्य शब्दाः। पुनः प्रश्नः भवति न चेत सामान्य शब्दाः प्रकृति प्रकृत्यर्थे वर्तते प्रत्ययः प्रत्यार्थे वर्तते। चेत सामान्य शब्दाः न भवन्ति तर्हि प्रकृति प्रकृत्यर्थं कथयेत् प्रत्ययः प्रत्यार्थं कथयेत् विशिष्टेन अर्थवत्ता न स्यात्। अनेन किं स्पष्टं भवति तत्र तात्पर्यम् एतदेव यत् यद्यपि अर्थवत्ता प्रकृति प्रत्यय विशिष्ट समुदाये वर्तते तस्यै प्रयोगात् तथापि तन्निष्ठा या अर्थवत्ता स प्रकृतौ आरोप्य अर्थवत्वं स्वीकृत्य तस्य अर्थवत्ता स्वीक्रियते। एवं भूतः विचारः अत्र भवति। अग्रे पुनः अपि यः विचारः पूर्वं कृतः आसीत् वर्णानां तत्र प्रातिपदिकसंज्ञा भवितुमर्हति न वा स एव विषयः पुनरुत्थाप्यते। किं पुनः इमे वर्णाः अर्थवन्तः आसीत् अनर्थकाः। ये वर्णाः सन्ति अ क ख प्रभृतयः तेषाम् अर्थवत्ता वर्तते न वा आवश्यकतेन अर्थकाः वर्तते। एतस्मिन् विषये अस्माभिः विचारः कृतः आसीत् यत् अयं प्रश्नः पदघटकानां वर्णानां कृते वर्तते। पदघटकाः ये वर्णाः वाक्यघटकाः ये वर्णाः ते अर्थवन्तः सन्ति अनर्थकाः वा इति प्रश्नः। ये च वर्णाः स्वातन्त्र्येण प्रयोगार्हाः अर्थविशेषं स्वयमेव उपस्थापयन्ति ते तु अर्थवन्तः सन्त्येव। यथा अकारः वासुदेवः इह लक्ष्मीः उह उमेशः एवं रूपेण कश्चन एकार्थकोशे एतेषां वर्णानां कश्चन विशिष्टार्थः प्रयुक्तः तस्य प्रयोगोऽपि वेदे लोके च वर्तते। फलतः तेषां तु अर्थवत्ता अस्त्येव। फलतः तेषां विषयं प्रश्नः नास्ति किं पुनः इमे वर्णाः अर्थवन्तः आविशत् अनर्थकाः। किन्तु पदवाक्यघटकाः ये वर्णाः सन्ति ते अर्थवन्तः सन्ति न वा अर्थवन्तः सन्ति। यथा कृष्ण इति शब्दः प्रयुक्तः वर्तते समुदाय तत्र क्रीग घटकः ककारः ऋकारः षकारः णकारः एते तद्घटकाः ये वर्णाः सन्ति ते प्रश्नः वर्तते किं पुनरिमे वर्णाः अर्थवन्तः आसीत् अनर्थकाः। अत्र वार्तिककारः कथयति वर्णस्य अर्थवदनर्थकत्वे उक्तम्। वर्णः अर्थवान् भवति अनर्थको भवति एतस्मिन् विषये
पूर्वमेव विचारः सञ्जातः। एतस्य सूत्रस्य तत्र प्रारम्भे एव तत्र आगतः अयं विचारः। तमेव विचारं स्मारयति भाष्यकारः। अर्थवन्तो वर्णाः धातु प्रातिपदिक प्रत्यय निपातानाम् एकवर्णानाम् अर्थदर्शनात् वर्णवृत्ते च अर्थान्तर गमनात् वर्णानुपलब्धौ च अनर्थगतेः संघातार्थवत्वाच्च। एतानि वार्तिकानि तत्र पठितानि सन्ति। अर्थवन्तो वर्णाः, वर्णाः अर्थवन्तः सन्ति। कथं? धातु प्रातिपदिक प्रत्यय निपातानाम् एकवर्णानाम् अर्थदर्शनात्। यथा इणगतौ धातुः, इङध्ययने इति धातुः। तो अत्र इणगतौ धातुः एति तः यन्ति इति धातुः अयं गत्यर्थकः प्रसिद्धः। तो एक वर्णः अयं धातुः स च अर्थवान् वर्तते। एवं प्रातिपदिकाः अपि यथा अकारः, इकारः, उकारः एतानि प्रातिपदिकानि अर्थवती भवन्ति। प्रत्ययोऽपि तत् एकः यथा अण् प्रत्ययः भवति, तत्र अण् प्रत्ययः। एवं तत्र ण प्रत्ययः, क प्रत्ययः, एते सर्वे प्रत्ययाः एकवर्णरूपाः, तेऽपि अर्थवन्तः भवन्ति। एवं निपाताः अपि यथा च ह अथवा प्र प प्र एते निपाताः अपि तत्र सार्थकाः भवन्ति। तो एवं एकवर्णानाम् एतेषां धातु प्रातिपदिक प्रत्यय निपातानाम् अर्थदर्शनात् इति वक्तुं शक्यते। यद् वर्णाः तत्र सार्थकाः भवन्ति, यदर्थकाः एव न भवन्ति। रथान्तरगमनात् वर्णानुपलब्धौ च अनर्थगते। समुदायेऽपि यदा कस्यचित् वर्णस्य विद्यमाने कश्चन अर्थः गम्यते, तस्य अभावे न गम्यते। तो वर्णानुपलब्धौ चानर्थगतेः, अन्यस्य अर्थस्य अवगति। अनेन संघातार्थवत्वाच्च, संघातोऽपि अर्थवान्। तात्पर्य किम्? येषां पृथग्भूतानां वर्णानां कश्चन अर्थः गम्यते, ते वर्णाः अर्थवन्तः सन्ति। समुदाय घटकाः ये वर्णाः सन्ति, तत्र समुदायः हि अर्थवान् भवति। तद् घटकाः वर्णाः तम अर्थं न प्रस्तुवन्ति इति कृत्वा ते तादृशरूपेण अर्थवन्तः न भवन्ति। संघातस्य एकार्थत्वात्, संघातः एव तत्र अर्थवान् भवति, एकस्य अर्थोपस्थापकः भवति। अतः संघात घटका ये वर्णाः ते अनर्थकाः भवन्ति। तस्मात् संघात घटकात् वर्णात् सुप्रत्ययः न भवति अनर्थकत्वात्। अतः शुभभावो वर्णात्, संघातस्यैकार्थवत्वात् शुभभावो वर्णात् इति भाष्यकारः उक्तवान्। तात्पर्यम् एतदेव, येषां वर्णानां पृथक्तया प्रयोगेण कश्चन अर्थः गम्यते, तथा भूताः वर्णाः धातु प्रातिपदिक प्रत्यय निपात रूपाः, तेषां प्रातिपदिक संज्ञा भवितुम् अर्हति पृथक्तया। ये च वर्णाः समुदाये वर्तन्ते, तेषां पृथक्तया अर्थ प्रसिद्धिः तद् घटकानां वर्णानां न भवति। फलतः तद् घटक वर्णात् अनर्थकत्वात् तस्मात् सुबुत्पत्तिर्नैव जायते इति विचारः। एवं अत्रोच्यते
अनर्थकास्तु प्रतिवर्णम अर्थानुपलब्धे वर्णो व्यत्ययपायोपजन विकारेषु अर्थदर्शनात्। तो प्रतिवर्ण अर्थानुपलब्धे, अनर्था वर्णः अनर्थकाः के प्रतिवर्णम तत्र समुदाय घटक प्रतिवर्णम वर्णार्थ से अनुपलब्धे वर्ण व्यत्ययपायोजन विकारेषु अर्थदर्शनात्। एवं भूतः कश्चन विचारः स समागतः तस्य विषये अपरोपि विचारः अत्र अवशिष्टः वर्तते। तस्मिन् विषये वयं तत्र श्वः विचारं कर्ता स्मः। अधुना अत्रे विरम्यते। जयतु संस्कृतं, जयतु भारतं। सर्वेभ्यो नमः।